चण्डिकायै नमः। मुञ्चण्डरूपेशायै नमः। मुञ्चामुण्डायै नमः। मुञ्चक्रधारिणे नमः। देव्यै नमः। मुन्द्रैलोक्यविजयोत्तमायै नमः। मुञ्जत्यलक्ष्मी नमः। मुङ्क्रियालक्ष्मी नमः। मोक्षलक्ष्मी नमः। प्रसादिने नमः। मायै नमः। मुं भगवत्यै नमः। मुं दुर्गायै नमः। मुं चान्त्यै नमः। मुं दाक्षायिणी नमः। मुं चिकायै नमः। मुं प्रत्यङ्गिरायै नमः। मुं दारायै नमः। मुं वीलायै नमः। मुं लोकमात्रे नमः। मुं हरिप्रियायै नमः। मुं पार्वत्यै नमः। मुं परमायै नमः। मुं देव्यै नमः। मुं ब्रह्मविद्याप्रदायिने नमः। मुं अरूपायै नमः। मुं बहुरूपायै नमः। विरूपायै नमः। मुं विश्वरूपिणे नमः। मुं पञ्चभूतात्मिकायै नमः। मुं अग्नि नमः। मुं परायै नमः। मुं परमात्मिकायै नमः। वाग्मिनी नमः। मुं अविषे नमः। मुं रज्जदेवतायै नमः। मुं देवमात्रे नमः। मुं सुरेशनायै नमः। मुं वेदगर्भायै नमः। मुं अम्बिकायै नमः। धृतये नमः। मुं जग्गायै नमः। मुं जारये नमः। मुं क्रियाचित्ते नमः। मुं प्रकृत्यै नमः। मुं मोहिने नमः। मक्षे नमः। मुं नित्यविद्यायै नमः। मुं महाविद्यायै नमः। मुं गुणविद्यायै नमः। मुं विभावर्यै नमः। मुं ज्योतिष्मत्यै नमः। मुं चण्डिकायै नमः। मुं चण्डरूपेशायै नमः। मुं चामुण्डायै नमः। मुं चक्रधारिणे नमः। देव्यै नमः। मुं त्रैलोक्यविजयोत्तमायै नमः। मुं जत्यलक्ष्मी नमः। मुं क्रियालक्ष्मी नमः। मुं मोक्षलक्ष्मी नमः। मुं प्रसादिने नमः। मायै नमः। मुं भगवत्यै नमः। मुं दुर्गायै नमः। मुं चान्त्यै नमः। मुं दाक्षायिणी नमः। मुं चिकायै नमः। मुं प्रत्यङ्गिरायै नमः। मुं दारायै नमः। मुं वीलायै नमः। मुं लोक